गंधबाहो गंधसिंधुर्बृंदगः गंधादिपूजितो गव्यभुक्ता गर्गादिसन्नुतः गरिष्ठो घरविद्गर्वहरो घरविभूषणः कविष्ठो गर्जितारावो गभीरहृदयो गभीरपुष्टहरो गर्भप्रदो गर्भापरक्षकः गर्भाधारो गर्भवासी शिशुप्रदायकः गरुत्मतुल्यचवनो गरुडध्वजवन्दितः गयेडितो गयाश्राद्धा फलदश्च गयाकृतिः गदाधरावतारी च गन्धर्वनगरार्चितः गन्धर्वगानसन्तुष्टो गरुडाग्रजवन्दितः गणरात्रसमाराध्यो गर्हणस्तुतिसाम्यतीः गर्भावनाभिर्गव्यूतिः दीर्घतुण्डो गवस्तिमान् गर्हिताचारदूरश्च गरुडोपलभूषितः गजानि विक्रमो गन्धमोषवाची गतश्रमः गवेषणीयो गहनो गहनस्तमुनिस्तुतः कवयच्चिद्गण्डविद्गह्वा रापदवारणः गजदन्तायुधो गर्जत्रिपुक्तो गजकर्णिकः गजचर्मामयच्चेत्ता गणाध्यक्षो गणार्चितः गणिकानर्तनप्रीतो गर्जन् गन्धप्रियः गन्धकादिरसाधीशो